अस्याम ईपीजी पाठशालायां भवतां स्वागतम्। मम नाम डॉक्टर देवेंद्र प्रसाद मिश्रः। अहं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य वेद विभागे सहायकाचार्योऽस्मि। इतः पूर्वं ऋग्वेदस्य ब्राह्मणस्पति सूक्तस्य आदितः 10 मंत्राणां विषये भवता सम्यक् ज्ञानं प्राप्तम्। इदानीम् एतस्मिन् पाठे भवान् ऋग्वेदस्य ब्राह्मणस्पति सूक्तोक्त अवशिष्ट मंत्राणां तत्रोपदिष्टानां विषयाणां च अध्ययनं करिष्यति। वर्णितं हि पुरस्तान् मंत्रेष्वर्थत्रयत्वम् अग्नीन्द्र सूर्य विष्णु ब्राह्मणस्पति प्रभृति देवान् उद्दिश्य कथितेषु मंत्रेष्वेवार्थ त्रय गवेषणा कार्या इति। अग्नीन्द्र ब्राह्मणस्पति प्रभृतयः प्राकृतिक शक्तयो देवाः। इमे च देवाः प्राकृतिकार्थेन सहादिभौतिकाध्यात्मिकाद्यर्थान् अप्यविदधति। वेदेषु प्रायो देवानामेव वर्णनो मतः शनैः शनैः देवता शब्दौ पर्याय वाचिनौ जातौ। पाणिनिरपि देव शब्दात् स्वार्थे तल इति प्रत्ययं कृत्वा देवता शब्द सिद्धिं करोति। मंत्रेषु स्थाने स्थाने ब्राह्मणस्पति देवस्य महिमा वर्णितः। तत्त्वज्ञानस्य आध्यात्मिक ज्ञानस्य वा देवो ब्राह्मणस्पतिः। ब्राह्मणस्पति सूक्त मंत्रेषु सर्वत्र ब्राह्मणस्पति देवस्य निरतिशयो महिमा वर्णितः। मानव जीवने ब्राह्मणस्पति देवस्य कियन्मात्रं योगदानं वर्तते इति सूक्ताध्ययनेन ज्ञानं भवति। ब्राह्मणस्पति सूक्तं ऋग्वेदस्य महत्वपूर्ण भागं विद्यते। अस्मिन् पाठे ब्राह्मणस्पति सूक्तस्य 11तः 19 मंत्राणां परिचयः, ततः ब्राह्मणस्पति सूक्तस्य 11तः 19 पर्यन्त मंत्राणां महत्वं, ततः परं ब्राह्मणस्पति सूक्तोक्त 11 मंत्रतः 19 मंत्राणां प्रतिपाद्य विषयाः मूल पदपाठ व्याख्या सहिताः। ब्राह्मणस्पति सूक्तस्य परिचयः। ऋग्वेदस्य शाकल शाखायाः द्वितीय मंडलस्य 23 सूक्ते ब्राह्मणस्पति सूक्तं पठितं वर्तते। अस्य सूक्तस्य ऋषिर् ग्रीष्मदः ब्राह्मणस्पति देवता पंचदश्येकोनविंशो च त्रिष्टुभौशिष्टाः जगत्यः। मंत्रेषु स्थाने स्थाने ब्राह्मणस्पति महिमा वर्णितः। तत्त्वज्ञानस्याध्यात्मिक ज्ञानस्य वा देवो ब्राह्मणस्पतिः। ब्राह्मणस्पति सूक्त मंत्रेषु सर्वत्र ब्राह्मणस्पति देवस्य निरतिशयो महिमा वर्णितः। ब्राह्मणस्पतिना सह तुरीया परा वैखरी मध्यमा पश्यन्ती च वाणी संबद्धा। सा गणानां गणपति कवीनां कवि ज्येष्ठराजः सत्यः कृतब्रह्मा सहसस्पुत्रः बृहस्पतिः होता ब्रह्मद्विषस्तपनः विचक्षणः सप्तास्यः सप्तरश्मिः विश्ववारः स्वावेश इति रूपेण स्तुतः। मानव जीवने ब्राह्मणस्पति देवस्य कियन्मात्रं योगदानं वर्तते इति सूक्ताध्ययनेन ज्ञानं भवति। ब्रह्मयज्ञ कर्तुः मानवस्य यजमानस्य वा पार्श्वे शक्तिः सुमतिः सन्ततिश्च जायते। अस्माद् व्याख्यानादिदं निर्गतं भवति यत् ब्राह्मणस्पतिरेव बृहस्पति इति। एवं ब्राह्मणस्पति देवस्य महिमा वर्णन प्रसंगे तदीयानां नामान्तरोपस्थापित देवतानामपि महिमा वर्णनं तदीय एव महिमा वर्णनिति ज्ञातव्यम्। सूक्तेऽस्मिन् ब्राह्मणस्पति देवताया ऐश्वर्यं स्पष्टतया प्रतिपादितमुपलभ्यते। ब्राह्मणस्पति सूक्तस्य 11तः 19 पर्यन्त मंत्राणां महत्वम्। ब्राह्मणस्पति सूक्तं ऋग्वेदस्य महत्वपूर्णं विद्यते। एतस्मिन् सूक्ते ब्राह्मणस्पति देवस्य महिमा वर्णितमस्ति। अस्याः ब्राह्मणस्पति देवतायाः
महाभाग्यात् नानानामधेयानि ऋग्वेदे समुपलभ्यन्ते। द्वितीय मंडलस्य 23 सूक्ते ब्रह्मणस्पति देवतायाः अभिधान भूयस्त्वं दृश्यते। ग्रीष्मदो नाम ऋषिः ब्रह्मणस्पति देवानुद्दिश्येदं कथयति। सा बृहस्पतिः संग्रामेषु योद्धृभिः स्वरक्षणार्थम् आह्वातव्यः नमसोपसद्यः सर्वैर्नमसोपसरणीयः। किंच संग्रामेषु रक्षार्थं गमनशीलः तथा धनं धनं सनिता संभक्ता दाता बृहस्पतिः। हे बृहस्पते अतिशयेन तिग्मया तापकारिण्या हेत्या राक्षसान् तापय। ये राक्षसाः युद्धेषु दृष्टपराक्रमं त्वां निन्दाया विषयं कृतवन्तः तान् तापयेति। तव सर्वैः प्रशंसनीयं यत् वीर्यं पूर्वमासीत् तत् अधुना प्रकटीकुरु। तेन च वीर्येण परिवदतः निन्दकान् असुरान् विशेषेण वाधस्व। सूक्ते ग्रीष्मदो नाम ऋषि पुनः कथयति। हे बृहस्पते अर्यः श्रेष्ठो ब्राह्मणः सर्वान् कामानतीत्य यत् ब्रह्मवर्षं तेजः अर्हात् पूजयेत्। ब्राह्मणेषु दीप्तियुक्तं ज्ञानोपेतं ब्रह्मवर्चसं विशेषेण दीप्यते। चयनीयं ब्रह्मवर्चस रूपं द्रविणम् अस्मासु निधेहि। यद्वा अर्य उदारोपि त्वया दत्तं धनम् अतीवार्हात् श्रद्धधीत। यच्च त्वद्दत्तं धनं जनेषु तव स्तोत्रं कुर्वाणेषु दीप्तियुक्तं कर्म साधनं च विभाति। यच्च धनं सबसा अन्नादि समृद्धया दीदयत स्वाश्रयं दीपयति तादृशं धनमस्मासु धेहि। तथा च ब्राह्मणं बृहस्पते अतिजदर्यो अर्हादित्येतया परिदध्यात् तेजस्कामो ब्रह्मवर्चस कामो अतीव वान्यान् ब्रह्मवर्चस मर्हति। द्युमदिति द्युमदिव वै ब्रह्मवर्चसं भाति। यद्दीदयक्षवस ऋतः प्रजातेति दीदा एव वै ब्रह्मवर्चसं तदस्मासु द्रविणं देहि। चित्रमिति चित्रमिव वै ब्रह्मवर्चसं ब्रह्मवर्चसी ब्रह्म यशसी भवति। अस्मिन् सूक्ते अस्य ब्रह्मणस्पति सूक्तस्य मंत्रभाष्येपि सायणाचार्यः ब्रह्मणस्पति बृहस्पति देवयोरैक्यं स्वीकुरुते। ब्रह्मणस्पति देवस्यैश्वर्यं च प्रत्यक्षमेव अनेन सूक्तेन ऋषिः परम पुरुषार्थ साधनं परब्रह्म ज्ञानं स्तुतवान्। बृहस्पति रनेन सूक्तेन विदित वेदार्थान् बलान् दृष्ट्वा स्मयमानः स्वात्मानं संबोध्याः। हे बृहस्पते गवाम् आवारको बलेनाधिष्ठितः पर्वतः तव श्रिये आश्रयणार्थं विवृतद्धारताम गच्छत। ततस्त्वं यत् गवां समूहं निरगमयः तदा इंद्रेण सहायेन युक्तस्त्वं वृत्रासुरेण परिवृतं परितः आक्रान्तं स्थानभूतं मेघं नितराम् अधोमुखो मकार्षिः। सऋषिः पुनः कथयति। हे ब्रह्मणस्पते ब्रह्माणं स्तोत्राणाम् अधिपते अस्य जगतः नियामकः अस्मदीयमिदं ब्राह्मणस्पत्यं सूक्तं बुध्यस्व। त्वं पुत्र पौत्रादि लक्षणं संतानं जिन्व। अतो वयम् अस्मिन् यज्ञे शोभन पुत्र पौत्राः सन्तः प्रभूतमिदं स्तोत्रं ब्रूयाम। ब्राह्मणस्पति सूक्तोक्त 11 मंत्रतः 19 मंत्राणां प्रतिपाद्य विषयाः। ॐ अनानुदो वृषभो जग्मिराहवं निष्टप्ता शत्रुं पृतनासु सासहिः। असि सत्यऋणया ब्राह्मणस्पतौ ग्रस्यचिद्दमिता वीरहर्षिणः। हे ब्राह्मणस्पते बृहस्पते अनानुदः अनुपश्चात् ददातीत्यनुदः दात्रंतर शून्यः वृषभः कामानां वर्षिता आहवं युद्धं जग्निराहुवं शत्रुं सातै तारं निष्टप्ता नितरां तस्य तापकः पृतनासु युद्धेषु सासहि शत्रूणामभि भविता सत्य यथार्थमसि
ऋणया ऋणस्य यावयितासि उयस्य उग्रस्य दमिता दमयिता विदुहर्षिणः दृढहर्षस्य कामुकस्य नास्तिकस्य जनस्य चिद्दमितासि ॐ अदेवेन मनसाय ऋषण्यति सासामुग्र मन्यमानो जिघांसति बृहस्पते मा प्रणक्तस्य नो वध निकर्म मन्युम दूरे वत्स सर्धतः। हे बृहस्पते ब्राह्मणस्पते यह पुमान अदेवेन देवान् मन्यमानेन असुरवृत्ति विशिष्टेन मनसा हृदयेन अस्मान् दिशस्यति हिंसां कर्तुमिच्छति सा मूयः अस्मान् हिंसकस्य च हे बृहस्पते तत्स जनस्य वधः हिंसा कुरु तैः सह प्रणक् संपर्को मा भवतु तत्स वधा हिंसा भवतु मन्युं क्रोधं दूरे वत्स सर्धतः त्वत्प्रसादात् निराकुर्मः एतादृशः शत्रुः त्वत्प्रसादात् विनश्यतु अस्माकं क्षतिः मा भवेत्। ॐ भरेषु हव्यो नमसोपसद्यो गन्तावारेषु सनिता धनं धनं विश्वा इदर्यो अविदिप्सो मृध बृहस्पतिर्वि ववर्हारथान इव। सा बृहस्पति भरेषु संग्रामेषु हव्ययोधिभिः नमसोपसद्य संग्रामेषु रक्षार्थं गमनशीलः भव। धनं धनं बहुधन सनिता दाता अविदिप्सः अभिभवनेच्छावती हि विश्वा सर्वाः एव मृदा हिंसा संग्रामं वा रथान् स्यन्दनान् इव यथा विववर्ह विशेषेण पूर्णतया शिथिलीचकार यथा शत्रवः अस्माकमुपरि आक्रमणं मा कुर्युः तत्प्रसादात् शत्रुं पराजयितुं वयं समर्था भवेम। ॐ तेजिष्ठया तपनी रक्षसस्तप ये त्वा निदेदधिरे दिष्टिवीर्यम् आविस्तत्कृष्व यदसत्तौख्यं बृहस्पते परिरापो अदर्य। हे बृहस्पते हे ब्राह्मणस्पते तेजिष्ठया अतिशयन्तिग्मया तपनी ताप संयुक्तया हेत्या रक्षसः राक्षसान् तप तापय संतापं देहि ये राक्षसाः त्वां भवन्तं निरे निन्दायाः विषयात् दधिरे कृतवन्तः यद्वीर्यं पौरुषमसत् आसीत् तद्वीर्यम् आविष्कृष्व प्रकटीकुरु तेन वीर्येण परिराप परिवदस्य निन्दकान् असुरान् व्यर्दय विशेषेण वधस्व। ॐ बृहस्पते अति यदर्यो अर्हाद्युमद्विभाति कर्तमज्जनेषु यद्दीदयक्षवसरित प्रजात तदस्मासु द्रविणं देहि चित्रम्। हे बृहस्पते ब्राह्मणस्पते यत् अर्यः श्रेष्ठ ब्राह्मणः सर्वान् कामान् अतीत्य यत् ब्रह्मवर्षं ब्रह्म तेजः अर्हात् पूजयेत् तेषु जनेषु ब्राह्मणेषु द्युमत दीप्तयुक्तं क्रतुमत ज्ञानोपेतं यद् ब्रह्मवर्चसं विभाति विशेषेण दीप्यते यच्च सवसावलेन स्वाश्रयं जनं दीदयत दीपयत चित्रं चयनीयं ब्रह्मवर्चस रूपं द्रविणं धनम् अस्मासु अस्माकं जनेषु देहि स्थापय तद्वहन वर्चस युक्तं ब्राह्मणं देहि जनेषु ब्राह्मणेषु ऋतं सत्यम अप्रजात ऋत प्रजात दीपयत ते ब्रह्मवर्चसं तेजः अस्मासु आधेहि स्थापय। ओम मानहास्तेनेभ्यो ये अभि बृहस्पते निरामिण रिपवोन्नेषु जागृधुः आदेवानामोहते विव्रयो हृदि बृहस्पतेन परः साम्नो विदुः। हे बृहस्पते मां नहि न अस्माकं स्तेनेभ्यः चौरेभ्यः रक्ष ये जना अभि सर्वतः द्रुहः द्रोहं कुर्वन्ति तेभ्यः रक्ष पदे
स्थाने निरामिणः नितरां रमणशीलां वयं भवेम। रिपवः हिंसकाः अन्येषु परकीयेषु धनम् अविकाञ्छन्ति। जगृदुः द्रविणां प्रतिगृह्णातु आ समन्तात् देवानाम् इन्द्रादिदेवानाम् अवहन्ति। तेभ्यो अस्मान् रक्ष परस्मात् शत्रून् विनाशय। साम ये न विदुः जानन्ति तान् विनाशय। सामवेदस्य मन्त्रान् स्तेनेभ्यो मानहिदाः ददतु। ओम विश्वेभ्यो हित्वा भुवनेभ्यस्परि त्वष्टा जनत्साम्नः साम्नः कविः सरीण चिद्रिणया ब्राह्मणस्पतिर्द्रोहो हन्ता महारितस्य धर्तरि। सरीण चिद्रिणया ब्राह्मणस्पतिर्द्रोहो हन्ता महारितस्य धर्तरि। हे ब्राह्मणस्पते हि यतः त्वां विश्वेभ्यः सर्वेभ्यः भूतजातिभ्यः उत्कृष्टं त्वाम् अजनत अजीजनत। ततः त्वं साम्नः साम्नः सर्वसां मंत्रान् जानाति। कविः क्रांतिदर्शी ऋणचित् स्तोत्रीणां मृणमिव। स्तोतारः यथाविधि ऋणरहिता भवेयुः तथा करणीयः। ऋणया पापरूपस्य ऋणस्य यवसिता पृथक्कर्ता द्रुहः द्रोहः द्रोहपूर्णकर्मणः कार्यस्य हन्ता विनाशकः ऋतस्य सत्यस्य यज्ञस्य वा। धर्तरि धारके धारकस्य यजमानस्य पापानां हन्ता भवसि। ओम तव श्रिये व्यजिहित पर्वतो गवां गोत्रमुदसृजो यदंगिरः। इंद्रेण युजा तमसा परिवृतं बृहस्पते निरपामौब्जो अर्णवम्। हे बृहस्पते ब्राह्मणस्पते गवां धेनूनां गोत्रं श्रियं आवरणार्थं व्यजिहित विवृतं वार्ताम गच्छतां। ततस्त्वम् इंद्रेण इंद्रदेवेन युवा युवकेन सहायकेन युक्तस्त्वं तमसा वृत्रासुरेण वरीवृतं परितः आक्रान्तं अपां जलानाम् अर्णवं समुद्रं निरपाम नितराम अधोमुखम अकारसीः। ततः परम ओम ब्रह्मणस्पते त्वमस्यन्ता सूक्तस्य बोधितनयं च जिन्वा विश्वं तद्भद्रं यदवन्ति देवा बृहत्वदेव विदथे सुवीराः। हे ब्रह्मणस्पते बृहस्पते स्तोत्रीणाम् अधिपते अस्य एतस्य जगतः यन्ता नियामकस्त्वं सूक्तस्य अस्मदीयां ब्राह्मणस्य सूक्तं स्तुतिं जानीहि। तनयं पुत्रपौत्रादिकं जिन्म स्नेहं कुरु। भवादृशाः देवाः देवजनाः यदवन्ति रक्षन्ति तत्तादृशं विश्वं सर्वं भद्रं कल्याणं भवति। अतो वयं विदथे अस्मिन् यज्ञे सुवीराः पुत्रपौत्रादि सहिताः सन्तः बृहत् प्रभूतम् इदं स्तोत्रं वदेम कथयामः। सायणाचार्येण ब्राह्मणस्पति सूक्तस्यैकादशतः एकोनविंश पर्यन्त मंत्राणाम् ईदृशं विवेचनं कृतम्। अथैकादशी अनानुदो वृषभो जग्मि इति एकादश मंत्रस्य भाष्य। हे ब्राह्मणस्पते अनानुदः अनुपश्चात् ददातीत्यनुदः सा यस्य नास्तीत्यननुदः दाचं तरशून्य इत्यर्थः। अतएव वृषभः कामानां वर्षिता आहवम् आह्वयते त्यज्युद्धं जग्मिर्गता आद्रि गमः नेति किं प्रत्ययः तादौ ननीतीति गतेश्वरः पृतनासु संग्रामेषु सासहिः शत्रूणाम् अभिभविता एतादृशस्त्वं सत्यपराक्रमा सत्यप्रज्ञो वा असि ऋणया ऋणस्य यावयितासि यु मिश्रणयोः ल्यन्तस्य क्विपि ऋणि लोपे लोपो व्योर्वलीति
वलोपः किंच उग्रस्य चित ओजस्विनोपि दमितोपशमयिता वोढुहर्षिणो दृढ़ हर्षस्य कामुकस्य नास्तिकस्य चिद्दमितासि ततः अदेवेन मनसा यो इति द्वादश मंत्रस्य व्याख्या। यह पुमान् अदेवेन देवानां मन्यमानेन यद्वा असुर वृत्ति विशिष्टेन मनसास्मान् रिषण्यति हिनस्ति दूरस्युर्द्रविणस्युर्वृषण्यति रिषण्यतीति निपातितः यश्चोग्रः पापचित्तो मन्यमान आत्मानं बहवो मन्यमानः पुमान् सासा मुक्तस्य संसितारं यद्वा अस्माकम् आशंसां सासी त्रीणां मुग्र इति वा योजनीयम् अस्मान् जिघांसति हन्तुमिच्छति हन्तेः संयञ्जनगमां सनीति दीर्घा हे बृहस्पते तस्य वधः बध्यते अनेनेति वध आयुधं नोदात्तः किंच दूरे वस्य दुष्टगमनस्य सार्धतो बलवतः यद्वा दुष्टाविसन्धेर्वेगं कुर्वतस्तस्य मन्युं क्रोधं ज्ञानं वा निकर्म तत्प्रसादान्निराकुर्मश्च। अथ त्रयोदशी स बृहस्पतिर्वरेषु संग्रामेषु हव्यो योद्धृभिः स्वरक्षणार्थम् आहूतव्यो नमसोपसद्यः सर्वैर्नमसोपसदनीयः किंच वाजेषु गन्ता संग्रामेषु रक्षार्थं गमनशीलः तथा धनं सनिता संभक्ता दाता त्रिनन्तत्वात् षष्ठी प्रतिषेधः तथार्यः स्वामी बृहस्पतिरभिदीप्सो अभिभवनेच्छावतीर्विश्वायित सर्वाय मृधो हिंसकाः सेनारथानिव युंहे रथानिव युद्धे वेगेन परकीयान्नथानिव विववर्ह विशेषेण शिथिलीशकार यद्वायु शब्दश्चार्थे रथांश्च विववर्ह। अथ चतुर्दशी हे बृहस्पते तेजिष्ठया अतिशयेन तिग्मया तपनी तापकारिण्या हेत्या रक्षसो राक्षसांस्तप तापय ये राक्षसा दृष्टिवीर्यं युद्धेषु दृष्टपराक्रमं त्वां निदे निंदाया विषयं दधिरे कृतवन्तः तान् तापयेति समन्वयः ते तवोक्त्यं सर्वैः प्रशंसनीयं यद्वीर्यमसत् पूर्वमासीत् तदधुना कृष्व प्रकटीकुरु तेन च वीर्येण परिरापः परिवदतो निंदकानसुरान् व्यर्दय विशेषेण बाधस्व इत्यर्थः। सैषा सूक्ते पंचदशी ऋत प्रजात सत्येनोत्पन्न हे बृहस्पते अर्यः श्रेष्ठो ब्राह्मणः सर्वान् कामानतीत्य यद ब्रह्म वर्चसं तेजो अर्हात् पूजयेत अर्ह पूजायां लेट्यडागमः जनेषु ब्राह्मणेषु द्युमत् दीप्तियुक्तं क्रतुमत् ज्ञानोपेतं यद ब्रह्मवर्षं विभाति विशेषेण दीप्यते यच्च सवसा बलेन स्वाश्रयं जनं दीदयत् दीदयतिर् दीप्तिकर्म दीपयति चित्रं चायनीयं तद् ब्रह्म वर्चस रूपं द्रविणम् अस्मासु देहि निधेहि यद्वा अर्य उदारोपि त्वया दत्तं धनमती वार्हात् श्रद्धधीत यच्च त्वद्दत्तं धनं जनेषु तव स्तोत्रं कुर्वणेषु दीप्तियुक्तं कर्म साधनं च विभाति यच्च धनं सवसान्नादि समृद्धा दीदयत् स्वाश्रयं दीपयति तादृशं धनम् अस्मासु देहि तथा च ब्राह्मणं बृहस्पते अति जदर्योर्हादित्येतया परिदध्यात् तेजस्कामो ब्रह्मवर्चस्कामो अतीव वान्यान् ब्रह्मवर्चस मर्हति द्युमदिति द्युमदिव वै ब्रह्मवर्चसं विभातीति वीव वै ब्रह्मवर्चसं भाति यद्दीद यक्षवस् ऋत प्रजातेति दीदा येव वै ब्रह्मवर्चसं तदस्मासु द्रविणं देहि चित्रमिति चित्रमिव वै ब्रह्मवर्चसं ब्रह्मवर्चसी
ब्रह्म यशसी भवति। बृहस्पते अतिजदर्यो अर्हात् विमद्विभाति कृतमज्जनेषु यद्दीदयक्षवसरित प्रजा तदस्मासु द्रविणं देहि चित्रं मा इति। अथ षोडशी। हे बृहस्पते नोऽस्मान् स्तेनेभ्यः स्त्यानमस्ति ये स्विति स्तेना चौराः तेभ्यो मादाः तान् दर्शयति ये चौरा द्रुहः प्राणद्रोहस्य पदे स्थाने निरामिणो नितरां रमणशीला रिपवो हिंसकाः सन्तो अन्येषु परकीयेष्वभिजागृतुः अभिकाङ्क्षति गृधु अभिकाङ्क्षायां लिटिरूपम् ये च देवानां विब्रयो विशेषेण वर्जनम् ब्री ब्ली इति धातु वर्जने वर्तेते। व्री द्वी इति धातु वर्जने वर्तेते। य एवं विद्वान् द्रविणां प्रतिगृह्णाति नैनं दक्षिणाप्लीनाति इत्येकस्य वर्जनार्थे दृष्टस्याविवर्जनार्थत्वं तत् हृदि स्वकीये हृदय ओहते आवहन्ति देवानां यागान् स्तुतिश्च न करवामेति भान्यत इति यावत् मन्यन्त इति यावत् तेभ्योऽस्मान् मादो इति समन्वयः। ये पुमांसः साम्नः यात्वत्तः साममं यात्वत्तः परः परस्तादन्यदुत्कृष्टं साम यद्रक्षोघ्नं साम वै रक्षो हेति न विदुः न जानन्ति किन्तु सर्वसाधकं साम त्वामेव विदुषो अस्मान् स्तेनेभ्यो मा दाः। अथ सप्तदशी। हे ब्राह्मणस्पते त्वष्टा प्रजापतिर्विश्वेभ्यो भुवनेभ्यस्परि सर्वेभ्यो भूतजातेभ्यो उत्कृष्टं त्वाम् अजीजनत् खलु। ततस्त्वं साम्नः साम्नः सर्वस्यापि साम्नः कविः कु शब्दे अच इरिति इ प्रत्ययः उच्चारयिता कर्ता सी। यद्वा कविः क्रांतदर्शी त्वष्टा साम्नः साम्नः सर्वस्यापि साम्नः सारेण त्वामजीजनत् किंच स ब्रह्मणस्पतिर्महो महतरितस्य यज्ञस्य धर्तरि धारके जजमाने ऋणचित् स्तोत्रिकाम मृणमिव चिनोतीति ऋणाचित्। विषय संग्रहः ऋग्वेदस्य शाकल शाखायाः द्वितीय मंडलस्त्रयोविंश सूक्ते ब्रह्मणस्पति सूक्तं पठितं वर्तते। अनेन सूक्तेन ऋषिः परम पुरुषार्थ साधनं परब्रह्म ज्ञानं स्तुतवान्। उक्तं हि गणानां त्वा गणपतिं हवामहे कविं कवीनामुपवस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। ओम उक्तं हि गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणो ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। सा न मन्येत् अयमेवाग्नि इति अप्येते उत्तरे ज्योतिषी अग्नि उच्यते। यथा इंद्रम मित्रम वरुणमग्निमाहुः रथो दिव्यः स सुपर्णो गरुत्मान् एकं सद्विप्रा बहुधा वदन्त्यस्मि यमं मातरिश्वानमाहुः। इमं ऋग्वेद मंत्रं पुरस्कृत्य सायणः कथयति यद्यपीन्द्रादयस्तत्र तत्र हूयन्ते तथापि परमेश्वरश्चैवेन्द्रादि रूपेणावस्थानाद् विरोधः। स्वामी दयानन्दो अपि मंत्रमिमं पुरस्कृत्येन्द्रादीनि सर्वाणि नामानि परमात्मनः सन्तीति कथयति। सायण दयानन्दयोः अंतर्मिदं यत्सायण इंद्रादीनि परमात्मानो रूपाणीति दयानन्दश्चेन्द्रादीनि परमात्मनो नामानीति कथयति। श्री अरविंदो वेद मंत्राणां निगूढ़ान्
प्रतीकात्मकान् आध्यात्मिकान् वार्थान् स्वीकरोति। परन्तु यास्क इमं मंत्रं पुरस्कृत्य कथयति यत् इंद्रादीनि अग्नेरेव नामानि रूपाणि वा सन्ति। अतः निगूढ़ार्थाः वेदमन्त्राः मननेनैव बुध्यते। अस्मिन् पाठे ऋग्वेदस्य ब्रह्मणस्पति सूत्रस्यावशिष्टमन्त्राणां तत्रोपदिष्टानां विषयाणां चाध्ययनं भवता कृतं। धन्यवादः।